नमस्कार प्यारे भक्तों, स्वागत है एक बार फिर से आपके हमारे इस यूट्यूब चैनल एवं जिंदगी हिंदी व्यूज पर। प्यारे भक्तों, आज हम आपको माता लक्ष्मी का एक ऐसा चमत्कारिक मंत्र बताने जा रहे हैं जिसका नियमित 108 बार पाठ करने से आपके घर में पैसे की असूल मात्रा में बरसात होती है। प्यारे भक्तों, आपके जीवन में आ रही तमाम समस्या हमेशा के लिए दूर हो जाती है। साथ ही आपके आर्थिक क्षेत्र में पैसे से लेकर जो भी दिक्कत है हमेशा के लिए दूर होती है। प्यारे भक्तों, इसका नियमित 108 बार श्रवण मात्र करने से आपके जीवन में हमेशा खुशियाँ आनंद व साथ ही आपके जीवन व्यतीत होता है। तो प्यारे भक्तों, यह मंत्र आपको नियमित रूप से 108 बार सुबह व शाम को समय अवश्य सुनना चाहिए। इस मंत्र को नियमित जाप करने से आपके जीवन में विभिन्न तरह के परिवर्तन देखने को मिलेंगे। प्यारे भक्तों, चलिए जानते हैं उस चमत्कारिक मंत्र को। लेकिन प्यारे भक्तों, वीडियो के आगे बढ़ने से पहले अगर आपको वीडियो अच्छी लगे तो चैनल को लाइक और सब्सक्राइब करना ना भूलें। प्यारे भक्तों, मंत्र इस प्रकार है। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि। ओम श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं
दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्म्यै अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि।
ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनमहालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं
त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धनं देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय
प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवन महालक्ष्मीः
अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं त्रिभुवनः महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि। ॐ श्रीं ह्रीं महालक्ष्मीः अस्माकं दारिद्र्यनाशाय प्रचुरः धन देहि देहि।